शिवयोस्तनुजायास्तु श्रुतमन्दारशाखिने शिखिवर्यतुरङ्गाय सुब्रह्मण्याय मङ्गलम् भक्ताभीष्टप्रदायास्तु भवरोगविनाशिने राजराजादिवन्द्याय रणधीराय मङ्गलम् शूरपद्मादिदैतेय तमिस्रकुलभानवे तारकासुरकालाय बालकायास्तु मङ्गलम् वल्लीवदनराजीव मधुपाय महात्मने उल्लसन्मणिकोटीरभासुरायास्तु मङ्गलम् कन्दर्पकोटिलावण्यनिधये कामदायिने कुलिशायुधहस्ताय कुमारायास्तु मङ्गलम् मुक्ताहारलसत्कण्ठ राजये मुक्तिदायिने देवसेना समेताय दैवतायास्तु मङ्गलम् कनकाम्बरसंशोभिकटये कलिहारिणे कमलापतिवन्द्याय कार्तिकेयाय मङ्गलम् शरकाननजाताय शूराय शुभदायिने शीतभानुसमास्याय शरण्यायास्तु मङ्गलम् मङ्गलाष्टकमेतद्ये महासेनस्य मानवाः पठन्ति प्रत्यहं भक्त्या प्राप्नुयुस्ते परां श्रियम् इति श्रीसुब्रह्मण्यमङ्गलाष्टकस्तोत्रम्।